ప్రతిరోజు నిత్య దీపారాధనలో రెండు నిమిషాల్లో మహాలక్ష్మి అష్టకం లిరిక్స్ చూస్తూ ఇలా చక్కగా చదివేసుకోవచ్చు శ్రీ మహాలక్ష్మి అష్టకం नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवे महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवि महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महासिक्ते महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेसि जगन्माता महालक्ष्मी नमोस्तु ते स्वेदाम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मातः महालक्ष्मी नमोस्तु ते महालक्ष्मष्टकस्तोत्रम् यः पटे भक्तिमानरः सर्वसिद्धिमावाप्नोति राज्ञं प्राप्नोति सर्वदा पटे नित्यं महापापविनाशनं द्विकालं पटे नित्यं धनधान्यसमन्विता त्रिकालं पटे नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवे नित्यं प्रसन्नवरदसुभा